यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा यजुःपादभुजो गुह्यः प्रकाशो जङ्गमस्तथा अमोघार्थप्रसादश्च अभिगम्यः सुदर्शनः अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः अमोघार्थः प्रसादश्च अभिगम्यः सुदर्शनः उपकारः प्रियः सर्वः कनकः काञ्चनच्छविः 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 नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः नाभ नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः नाभिर्नन्दिकरो भावः पुष्करस्थपतिः स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः द्वादशस्त्रासनोश्चाद्यो यज्ञो यज्ञसमाहितः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः सगणो गणकारश्च भूतवाहनसारथिः सगणो गणकारश्च भूतवाहनसारथिः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः भस्मशयो भस्मगोप्ता स्तरुर्गणः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः भस्मशयो भस्मगोप्ता भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः लोकपालस्तथा लोको महात्मा सर्वपूजितः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः
आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः विशालशाखस्त्र विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः विशालशाखस्ताम्रोष्ठो ह्यम्बुजालः सुनिश्चलः कपिलः कपिशः शुक्लः आयुश्चैव परोपरः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः कपिलः कपिशः शुक्ल आयुश्चैव परोपरः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविघ्नेयः सुसारदः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविघ्नेयः सुसारदः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुसारदः गन्धर्वो ह्यदितिस्तार्क्ष्यः सुविज्ञेयः सुसारदः परस्वधायुधो देवो ह्यनुकारी सुबान्धवः परस्वधायुधो देवो ह्यनुकारी सुबान्धवः परस्वधायुधो देवो ह्यनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः वुग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः वुग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नलः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः स यज्ञारिः स कामारिर्महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करो धनः बहुधा निन्दितः सर्वः शङ्करः शङ्करो धनः बहुधा निन्दितः सर्वः शङ्करः शङ्करो धनः अमरेशो महादेवो विश्वदेवः सुरारिः अमरेशो महादेवो विश्वदेवः सुरारिः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्बुध्न्यो निलाभश्च
चेकितानो हविस्तथा अहिर्भु अहिर्बुद्ध्यो निलाभश्च चेकितानो हविस्तथा अहिर्बुद्ध्यो अहिर्बुध्न्यो निलाभश्च चेकितानो हविस्तथा యా హరి కూడా ఉంది పర్యాయ పదం హరిస్తథ అని కూడా మనం ఇక్కడ హవిస్తథ అని చెప్పుకుంటున్నాం ఏదైనా కానీ తప్పులేదు అజైకపాచ్చ కాపాలి త్రిశంకురజిత శివ अजैकपाच्चकापाली त्रिशङ्कुरजितः शिवः अजैकपाच्चकापाली त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतु स्कन्दो वैश्रवणस्तथा धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुरर्यमा सविता रविः प्रभावः सर्वगो वायुरर्यमा सविता रविः प्रभावः सर्वगो वायुर्यमा सविता रविः प्रभावः सर्वगो वायुर्यमा सविता रविः उषङ्गुश्च विधाता च मान्धाता भूतभावनः पुषङ्गुश्च विधाता च मां दाता भूतभावनः पुषङ्गुश्च विधाता च मां धाता भूतभावनः विभुर्वर्णविभावी च सर्वकामगुणावहः विभुर्वर्णविभावी च सर्वकामगुणावहः विभुर्वर्णविभावी च सर्वकामगुणावहः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी बलवांश्चोपशान्तश्च पुराणः पुण्यचञ्चुरी कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः कुरु कर्ता कुरु वासी कुरु भूतो गुणौषधः सर्वासयोदर्भचारी सर्वेषां प्राणिनां पतिः सर्वासयोदर्भचारी सर्वेषां प्राणिनां पतिः सर्वासयोदर्भचारी सर्वेषां प्राणिनां पतिः देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् देवदेवः सुखासक्तः
सदसत्सर्वरत्नवित् देवदेवः सुखासक्तः सदसत्सर्वरत्नवित् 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 कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्छदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्छदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनश्छदः सारग्रीवो महाजत्रुरलोलश्च महौषधः सारग्रीवो महाजत्रुरलोलश्च महौषधः सारग्रीवो महाजत्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थश्छन्दो व्याकरणोत्तरः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिद्धार्थकारी सिद्धार्थश्चन्दो व्याकरणोत्तरः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली सभावनः सारं गोनवचक्राङ्गः केतुमाली सभावनः सारं गोनवचक्राङ्गः केतुमाली सभावनः भूतालयो भूतपतिरहोरात्रमनिन्दितः भूतालयो भूतपतिरहोरात्रमनिन्दितः भूतालयो भूतपतिरहोरात्रमनिन्दितः भूतालयो भूतपतिरहोरात्रमनिन्दितः वाहितः सर्वभूतानां निलयश्च विभुर्भवः वाहिता सर्वभूतानां निलयश्च विभुर्भवः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यस्वो भोजनः प्राणधारणः अमोघः संयतो ह्यस्वो भोजनः प्राणधारणः अमोघः संयतो ह्यस्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः गोपालिर्गोपतिर्ग्रामो
गोचर्मवसनो हरिः। गोपालिर्गोपतिग्रामो गोचर्मवसनो हरिः। गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम्। हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम्। हिरण्यबाहुश्च तथा गुहापालः प्रवेशिनाम्। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः। गान्धारश्च सुवासश्च तपः सक्तो रतिर्नरः। तपःसक्तो रतिर्नरः। तपः सक्तो रतिर्नरः। तपः सक्तो रतिर्नरः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महागीतो महानृत्यो ह्यप्सरो गणसेवितः। महाकेतुर्महाधातुर्नैकसानुचरश्चिलः। महाकेतुर्महाधातुर्नैकसानुचरश्चिलः। महाकेतुर्महाधातुर्नैकसानुचरश्चलः। महाकेतुर्महाधातुर्नैकसानुचरश्चलः। आवेदनीय आदेशः सर्वगन्धसुखावहः। आवेदनीय आदेशः सर्वगन्धसुखावहः। आवेदनीय आदेशः सर्वगन्धसुखावहः। तोरणस्तारणो वातः परिधीपतिखेचरः। तोरणस्तारणो वातः परिधीपतिखेचरः। तोरणस्तारणो वातः परिधीपतिखेचरः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः। संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः। नित्य आत्मसहायश्च देवासुरपतिः पतिः। नित्य आत्मसहायश्च देवासुरपतिः पतिः। नित्य आत्मसहायश्च देवासुरपतिः पतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च शुसा आष आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः। आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः। आषाढश्च सुषाढश्च ध्रुवोऽथ हरिणो हरः। वपुरावर्तन्ते
वसुश्रेष्ठो महापथः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः तिरोहारी विमर्शश्च सर्वलक्षणलक्षितः सिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च रथयोगी च सर्वयोगी महाबलः अक्षश्च रथयोगी च सर्वयोगी महाबलः अक्षश्च रथयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायस्तीर्थदेवो महारथः समाम्नायो समाम्नायस्तीर्थदेवो महारथः समाम्नायो समाम्नायस्तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानवित् रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानवित् रत्नप्रभूतो रक्ताङ्गो महार्णवनिपानवित् అక్కడ కూడా రత్నాంగో అనుంది, అది పర్యాయం ఏదైనా పడుకోవచ్చు. మూలం విశాలో హ్యమృతో వ్యక్తావ్యక్తస్తపోనిధి मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधिरोहश्च शीलधारी महायशाः आरोहणोधिरोहश्च शीलधारी महायसाः आरोहणोधिरोहश्च शीलधारी महायसाः सेनाकल्पो महाकल्पो योगो युगकरो हरिः सेनाकल्पो महाकल्पो योगो युगकरो हरिः सेनाकल्पो महाकल्पो योगो युगकरो हरिः युगरूपो महारूपो महानागहनो वधः युगरूपो महारूपो महानागहनो वधः युगरूपो महारूपो महानागहनो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामाल शशीहरसुलोचनः बहुमालो महामालः शशीहरसुलोचनः बहुमालो महामालः शशीहरसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः
विस्तारो लवणः कूपस्त्रियुगः सफलोदयः विस्तारो लवण विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिलोचनो विषण्णाङ्गो मणिविद्धो जटाधरः त्रिलोचनो विषण्णाम्गो मणिविद्धो जटाधरः त्रिलोचनो विषण्णाम्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुख सरः सर्वायुधः सहः बिन्दुर्विसर्गः सुमुखः सरः सर्वायुधः सहः बिन्दुर्विसर्गः सुमुखः सरः सर्वायुधः सहः निवेदनः सुखाजात सुगन्धारो महाधनुः निवेदनः सुखाजातः सुगन्धारो महाधनुः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवानुत्थानः सर्वकर्मणाम् गन्धपाली च भगवानुत्थानः सर्वकर्मणाम् गन्धपाली च भगवानुत्थानः सर्वकर्मणाम् मन्थानो बहुलो वायु सकलः सर्वलोचनः मन्थानो बहुलो वायुः सकलः सर्वलोचनः मन्थानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहननो महान् तलस्तालः करस्थाली ऊर्ध्वसंहननो महान् तलस्तालः करस्थाली ऊर्ध्वसंहननो महान् छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयक्रमः छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्र सर्वदेवमयो गुरुः सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः पवित्रं त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः कनिष्ठः
कृष्णपिङ्गळः कनिष्ठः कृष्णपिङ्गळः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्माता शतघ्नीपासशक्तिमान् ब्रह्मदण्डविनिर्माता शतघ्नीपासशक्तिमान् ब्रह्मदण्डविनिर्माता शतघ्नीपासशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः अनन्तरूपो नैकात्मा तिग्मतेजाः स्वयम्भुवः अनन्तरूपो नैकात्मा तिग्मतेजाः स्वयम्भुवः अनन्तरूपो नैकात्मा तिग्मतेजाः स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिर्वातरं मनोजवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः ऊर्ध्वगात्मा पशुपतिर्वातरं मनोजवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः ऊर्ध्वगात्मा पशुपतिर्वातरंहा मनोजवः चन्दनी पद्मनालाग्रः सुरभुज चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्वी नीलमौलिः पिनाकधृत् कर्णिकारमहास्रग्वी नीलमौलिः पिनाकधृत् कर्णिकारमहास्रग्वी नीलमौलिः पिनाकधृत् उमापतिरुमाकान्तो जाह्नवीध्रुदुमाधवः उमापतिरुमाकान्तो जाह्नवीधृदुमाधवः उमापतिरुमाकान्तो जाह्नवीधृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः वरो वराहो वरदो वरेण्यः सुमहास्वनः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमन शत्रुहास्वेतपिङ्गळः महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गळः महाप्रसादो दमनः शत्रुहा श्वेतपिङ्गळः पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत् पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्
पीतात्मा परमात्मा च प्रयतात्मा प्रधानधृत्। అక్కడ కూడా అలాగే ప్రీతాత్మ పీతాత్మ అంతే. సర్వపార్శ్వముఖస్త్ర్యక్షో ధర్మ సాధారణో వరః. सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधरणो वरः। सर्वपार्श्वमुखस्त्र्यक्षो धर्मसाधारणो वरः। చరాచరాత్మా సూక్ష్మాత్మా అమృతో గోవృషేశ్వరః. चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। సాధ్యర్షిర్వసురాదిత్యో వివస్వానన్ సవితామృతః. साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः। साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः। వ్యాసः సర్గస్సు సంక్షేపో విస్తరః పర్యయో నరః. व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः। व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः। ఋతుः సంవత్సరో మాసः పక్షः సంఖ్యాసమాపనः. ऋतुः संवत्सरो मासः पक्षः संख्यासमापनः। ऋतुः संवत्सरो मासः पक्षः संख्यासमापनः। కళాకాష్ఠాలవామాత్రా ముహూర్తాః క్షపాక్షణాః. कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः। कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः। విశ్వక్షేత్రం ప్రజాబీజం లింగమాద్యస్తు నిర్గమః. विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः। సదసద్వ్యక్తమవ్యక్తం పితామాతా పితామహః. सदसद्व्यक्तमव्यक्तं पिता माता पितामहः। सदसद्व्यक्तमव्यक्तं पिता माता पितामहः। స్వర్గద్వారం ప్రజాద్వారం మోక్షద్వారం త్రివిష్టపం. स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम्। నిర్వాణం హ్లాదనశ్చైవ బ్రహ్మలోకః పరాగతిః. నిర్వాణం హ్లాదనశ్చైవ బ్రహ్మలోకः పరాగతిః. निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः। निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः। హ్లాదనశ్చైవ నిర్వాణం హ్లాదనశ్చైవ బ్రహ్మలోకः పరాగతిః. निर्वाणं ह्लादनश्चैव ब्रह्मलोकः परागतिः। निर्वाणं ह्लादनश्चैव
ब्रह्मलोकः परागतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवासुरगणाध्यक्षो देवासुरगणाग्रणीः। देवातिदेवो देवर्षिर्देवासुरवरप्रदः। देवातिदेवो देवर्षिर्देवासुरवरप्रदः। देवातिदेवो देवर्षिर्देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयोचिन्त्यो देवतात्मात्मसम्भवः। सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः। सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः। उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजोऽमरः। उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजो मरः। उद्भित्त्रिविक्रमो वैद्यो विरजो नीरजो मरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। विबुधोग्र विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः। सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः। सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः। गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः। गुहः कान्तो निजः सर्गः पवित्रं सर्वपावनः। गुहः
कान्तो निजः सर्गः पवित्रं सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रू राजराजो निरामयः शृङ्गी शृङ्गप्रियो बभ्रू राजराजो निरामयः शृङ्गी शृङ्गप्रियो बभ्रू राजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः अभिरामः सुरगणो विरामः सर्वसाधनः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः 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 स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः सिद्धार्थः सिद्धभूतार्थो चिन्त्य सत्यव्रतः शुचिः सिद्धार्थः सिद्धभूतार्थो चिन्त्यः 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 सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः అది భక్తానుగ్రహకారకः అది కూడా పర్యాయపదమే व्रताधिपः परं ब्रह्म भक्तानां परमागतिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः व्रताधिपः परं ब्रह्म भक्तानां परमागतिः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्